इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। सप्तमः श्लोकः एषः। अग्राह्यः शाश्वतः कृष्णः लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुब्धाम पवित्रं मङ्गलं परम् इत्येवं शब्दाः तत्र अग्राह्य इत्याद्यं नाम अग्राह्यः ग्रहीतुम् अशक्यः इन्द्रियादिभिः बाह्यकरणैः भगवान् ग्रहीतुम् अशक्यः इति कृत्वा अग्राह्यः इत्युच्यते। ग्रह उपादाने इति कश्चन धातुः अतः ण्यत् प्रत्यये ग्राह्यः अथवा ग्राह्यम् इति शब्दो जायते। न ग्राह्यः अग्राह्यः इति विग्रहो वक्तव्यः। अग्राह्याय नमः। ततः परं शाश्वतः सर्वदा विद्यमानः स्थिरः नित्यः इति शाश्वतशब्दस्य अर्थः। अयं शब्दः कथम् आगतः इत्युक्ते शश्वत् इति एकम् अव्ययं सदा विद्यमानं सार्वधिकं सर्वदा विद्यमानम् इत्यर्थे शश्वत् इति अव्ययम् एकम् अस्ति। ततः अण् प्रत्ययः शाश्वतः इति शब्दो जायते। शाश्वताय नमः। ततः परं कृष्णः इति शब्दः। कृष्ण इत्यत्र कृशविलेखने इति धातुः ततः नक् प्रत्ययः। कृशविलेखने इति धातोः विलेखनं खननम् इत्यादि अर्थाः भवन्ति। ततः नक् प्रत्ययः। आकरिषति इति कृष्णः। करिषति इति कृष्णः। करिषति आकरिषति इत्यर्थः। कृष्ण इति शब्दस्य वर्णविशेषः अपि अर्थः भवति। श्यामवर्णः कृष्णशब्दस्य श्यामवर्णः इत्येव अर्थः। यदि कृष्णशब्दः वर्णपरः स्वीक्रियते तर्हि तादृशः वर्णः अस्य अस्ति इति कश्चन प्रत्ययः मतुप्रत्ययः योजनीयः। तेन कृष्णः इति लभ्यते। एवञ्च श्यामवर्णवान् कृष्णवर्णवान् यस्य कृष्णवर्णः अस्ति सः कृष्णः इति मतुप्रत्ययः तस्य लुक् लोपः भवति। एवञ्च कृष्णः इति शब्दो लभ्यते इति एकम्। अथवा कृषधातुः सत्तार्थे सत्ता इत्यर्थे ग्राह्यः। धातूनाम् अनेके अर्थाः भवन्ति इति कृत्वा कृषधातुः सत्ता इत्यर्थे गृहीत्वा धातुं गृहीत्वा ततः इक् प्रत्ययः योजनीयः। एवञ्च कृषिः इति शब्दो लभ्यते। नः इति अन्यः शब्दः। नः इत्यस्य आनन्दः इत्यर्थः। एवञ्च सत्तारूपश्च असौ आनन्दरूपश्च इति कृषिश्च नश्च कथञ्चित् कृषिश्च नश्च कृष्णः इति अयं शब्दः लम्भयितुं शक्यते। काचन क्लिष्टा व्युत्पत्तिः प्रशोदरादिगणे शब्दस्य अन्वयं कृत्वा अस्मिन् अर्थे सत्तात्मकः आनन्दात्मकश्च इत्यर्थे कृष्णः इति शब्दः निष्पादयितुं शक्यते इति उच्यते। कृष्णाय नमः इति प्रयोक्तव्यम्। लोहिताक्षः इति अग्रिमं। लोहिताक्षः बहुव्रीहि समासः। लोहिते अक्षिणी यस्य सः लोहिताक्षः। लोहिते रक्ते अक्षिणी यस्य सः लोहिताक्षः। तत्र लोहितः लोहितः अथवा रोहितः रलयोरभेदं स्वीकृत्य शब्दः निष्पादनीयः। यतोहि अत्र रुहबीजजन्मनि इति कश्चन धातुः रुहधातुः रोहति इत्युच्यते किल। बीजं प्ररोहति रुहधातुः रुहबीजजन्मनि इत्येव धातूपदेशः। तस्मात् रुहधातोः तन् प्रत्यये रोहितः अत्र अवयवार्थः न विवक्षितः। एवञ्च अवयवार्थस्य अविवक्षायाम् अत्र रक्तवर्णः इत्यर्थः लभ्यते। अर्थो लभ्यते नाम अर्थे तस्मिन् अर्थे तस्य शब्दस्य रूढत्वात् सः अर्थः ग्राह्यः। एवम् अक्षिः इति शब्दः अपरः शब्दः। अक्षिः अश् धातुः
अशधातोः क्षिः इति प्रत्ययः तेन अक्षिः इति तत्त्वे अक्षिः इति रूपं भवति। एवञ्च एतत् शब्दद्वयं योजयित्वा समासं कृत्वा लोहिते अक्षिणी यस्य सः लोहिताक्षः इति कर्तव्यं। यद्यपि सः अक्षिशब्दः तथापि बहुव्रीहि समासे विशिष्य नच् प्रत्ययः इति कश्चित् प्रत्ययो भवति, तेन लोहिताक्षः इति लभ्यते। तथा च लोहिताक्षाय नमः इति अकारान्तशब्दस्य यथा चतुर्थ्यन्तं तथा प्रयोक्तव्यं। लोहिताक्षाय नमः। ततः प्रतर्दनः इति नाम। प्रतर्दनः प्रलये भूतानि हिनस्ति इति प्रतर्दनः। शब्दः कथं जायते इत्युक्ते उतृधिर् हिंसा अनादरयोः इति धातुः। उतृधिर् हिंसानादरयोः इति धातुः हिंसा इत्यर्थे अनादर इत्यर्थे च अयं धातुः भवति। तस्मात् धातोः ल्युप् प्रत्ययः कर्तुं शक्यते। तत्र उतृधिर् इति यद्यपि धातूपदेशे पठ्यते तथापि तृद् धातुः इति मन्तव्यं। तृद इत्येव। तर्हि तर्दनः, तत्र ल्युप् प्रत्यये तर्दनः इति लभ्यते। प्र इति योजनं कर्तव्यम्। उपसर्गयोजने प्रतर्दनः इति भवति। एवञ्च अन्ततो गत्वा धातोः अर्थं पश्यामश्चेत् हिंसाकर्ता, हिंसकः, हिंसां करोति अयं भगवान् इत्येव आगच्छति। हिंसां करोति इत्यस्य अर्थः कः इति अस्माभिः वर्णनीयं। नाम भगवान् सर्वसंहर्ता कदा प्रलयकाले। तर्हि प्रलयकाले सर्वस्य भूतजातस्य हिंसा नाम का, तत्र कारणेषु विलयं सम्पादयति भगवान् इति कृत्वा इयमेव अत्र हिंसा इति एतादृश अभिप्रायेण प्रतर्दनः इति भगवतः नाम सम्भवति। अकारान्तशब्दः प्रतर्दनाय नमः इति प्रयोक्तव्यं। प्रभूतः इति ततः परं। प्रभूतः भूधातुः कर्तरि कतप्रत्ययः भूतः इति भवति। प्र इति उपसर्गः। एवञ्च सर्वगुणैः सम्पन्नः प्रभूतः, ज्ञानैश्वर्यादि बहुविधैः गुणैः सम्पन्नः युक्तः इत्यर्थे प्रभूतः इति कृतान्तशब्दः प्रभूताय नमः इति भवति। सुलभं। ततः परं वर्तते त्रिककुब्धाम। त्रिककुब्धाम, ककुब् इत्यस्य दिक् इत्यर्थः। दिक् ककुभः, दिशः। त्रिककुब् तिसॄणां ककुभाम् अपि धाम। त्रिककुब्धाम तिसॄणां दिशां। दिक्शब्दः स्त्रीलिङ्गे भवति, ककुब् शब्दोऽपि तथैव। तिसॄणां ककुभां, ककुब् ककुभौ ककुभः इत्येवं शब्दः भवति। तत्र तिसॄणां त्रिविधानां ककुभां धाम आश्रयः। तिसॄणां ककुभामिति त्रिविधाः दिशः काः भवन्ति? ऊर्ध्व अधो मध्यः। ऊर्ध्वादिक्, मध्यदिक्, अधोदिक् इत्येवं याः तिस्रः दिशः भवन्ति ककुभः, तासां धाम स्थानम् इत्यर्थे त्रिककुब् धाम इति इदं पदं प्रवृत्तं वर्तते। तत्र ककुब् इति शब्दविषये किञ्चिदुच्यते। तत्र स्कुभ्नाति इति एकं क्रियापदं। द्योतते, प्रकाशते इत्यर्थे स्कुभ्नाति इति क्रियापदं भवति। केन स्कुभ्नाति इति, केन इत्यस्य सूर्येण, कशब्दस्य सूर्यः इत्यर्थं गृहीत्वा केन सूर्येण स्कुभ्नाति द्योतते इति सकारस्य लोपः कर्तव्यः। क्विबन्तशब्दः निष्पादनीयः। पुनः वर्णलोपः सम्पादनीयः पृषोदरादित्वं स्वीकृत्य। अथवा कं, कशब्दस्य वायुः इत्यर्थो वर्तते। कं वायुं स्कुभ्नाति, विस्तारयति इत्यर्थे वा अयं शब्दः सम्भवति इति लिखन्ति व्याख्याकाराः। एवञ्च ककुब् इति शब्दः एवं योजनीयः। अनन्तरं धाम इति अस्ति। ककुब्, त्रिककुब् धाम इति अस्ति। तत्र प्रसिद्धो धातुः धान्य धातुः। तस्य मनिन् प्रत्यये धाम इति लभ्यते। धारणस्य अधिकरणं, धारणस्थानं, धातोः धारणपोषणयोः, धान्य धारणपोषणयोः इति धातुः। तस्य अधिकरणार्थे मनिन् प्रत्ययः। तर्हि धारणाधिकरणं, धारणं यत्र जायते तत् धारणाख्यं कार्यं यस्मिन् जायते, सर्वस्य अस्य धारणं यत्र भवति तदेव भगवान् इत्यर्थे भगवतः स्तुत्यर्थं धाम इति त्रिककुब् धाम, तिसॄणां
तगुभां धाम आश्रयः इति पूर्वोक्त एव अर्थः। त्रिककुब् धाम नकारान्तशब्दः। एवञ्च त्रिककुब् धाम्ने नमः, धाम्ने नमः, त्रिककुब् धाम्ने इति प्रयोक्तव्यं। केचन तु इदं नामद्वयम् इति स्वीकुर्वन्ति। तथा चेत् त्रिककुभे नमः, धाम्ने नमः इति प्रत्येकं प्रयोक्तव्यं। त्रिककुभे नमः, धाम्ने नमः इति एतदपि समाप्तम्। अनन्तरं पवित्रम् इति पदम्। पवित्रम् इति नाम शुद्ध्यति अनेन इति पवित्रं, शुद्ध्यति अनेन इति पवित्रं। तत्र कथं शब्दः कथं जायते इत्युक्ते पूञ् पवने इति कश्चन धातुः। पूञ् पवने यः पावयति, पवित्रयति, संशोधयति, मालिन्यम् अपाकरोति इत्येवम् अर्थो वर्तते। कर्तरि अर्थे इत्र प्रत्ययः, पूञ् धातोः कर्तरि इत्र प्रत्ययः, पवित्रं पवित्रम् इति शब्दो लभ्यते। पावनकर्तृ, शोधनकर्तृ इत्यर्थः। शोधनकार्यस्य यः कर्ता भवति सः भगवान्। पवित्राय नमः, पवित्राय नमः इति। एवञ्च कर्तरि भवतु अथवा शुद्ध्यति अनेन इति यदि करणव्युत्पत्तिः स्वीक्रियते तर्हि मन्त्रः गृहीतुं शक्यते। भगवतः मन्त्रस्वरूपत्वम् आरोप्य भगवतः स्तुतिः क्रियते इति वा व्याख्यानं कर्तव्यं। पवित्राय नमः। मङ्गलम् इति अग्रे। मङ्गलम्, मङ्गलं नाम कल्याणं, शोभनं, शिवम् इत्यर्थो वर्तते मङ्गलम्। मङ्ग्यते प्राप्यते सुखम् अनेन इति मङ्गलम्। मङ्ग्यते, मङ्ग्यते प्राप्यते, मङ्ग्यते इत्यस्य प्राप्यते इत्यर्थः। सुखम् इति अस्माभिरेव योजनीयम्। एवञ्च येन शान्तिः प्राप्यते, सुखं, निर्दुष्टं सुखं प्राप्यते, तदेव मङ्गलम् इति। एवं मङ्गलशब्दस्य अर्थः। मङ्गधातुः वर्तते, मङ्गधातोः लच् प्रत्ययः, लच्, मङ्गलं। भगवान् सर्वमङ्गलस्वरूपः इति प्रसिद्धं, तस्मात् मङ्गलम् इति नाम्ना कीर्त्यते। अथवा मङ्गलं करोति इति मङ्गलम् इत्यपि सम्भवति। तत् करोति इति पचाद्यच् प्रत्ययः, नियन्तात् अच् प्रत्ययः, तर्हि मङ्गलं करोति अयं भगवान्, सर्वेषां कृते मङ्गलं करोति इति कृत्वा मङ्गलम् इति शब्दो जायते। मङ्गलाय नमः इति प्रयोक्तव्यं। पवित्रं मङ्गलम् इति पदद्वयं नपुंसकलिङ्गे प्रयुक्तम् इत्युक्ते ब्रह्म इति नपुंसकलिङ्गं विशेष्यपदं मनसि निधाय तथा प्रयुक्तम् इति मन्तव्यम्। अनन्तरं परं मङ्गलं परम् इति वर्तते। परम्, उत्कृष्टम् इति शब्दस्य अर्थः। उत्कृष्टं परं, तत्र कश्चित् धातुः पिपुर् धातुः इति वर्तते। पिपर्ति, पिपर्ति इति क्रियापदं भवति। ततः अच् प्रत्ययः तदानीं परः इति लभ्यते। सर्वोत्कृष्टः इति तस्य अर्थो भवति। सामान्यतः परस्मै इति प्रयोक्तव्यं, परन्तु अस्मिन् अर्थे सर्वनामसंज्ञा नास्ति, अतः स्मै इति आदेशो न भवति इति कृत्वा सामान्यतः अकारान्तपुल्लिङ्ग रामशब्दस्य यथा रूपं भवति तद्वत् पराय नमः इति प्रयोक्तव्यम्। उत्कृष्टः इत्यर्थे सर्वनामसंज्ञा नास्ति परशब्दस्य, तस्मात् पराय नमः इत्येव प्रयोक्तव्यम्। इत्थं सप्तमः श्लोकः व्याख्यातः।